सर्वसिद्धिप्रद बगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीबगलामुखी चित्शक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाकस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति चिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च नर्मदा धनदा धना चण्डदर्पहरी देवी शुम्भासुरनिबर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटवहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वामुद्गरधारिणी भक्तानन्दकरी देवी बगला परमेश्वरी अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम् राजानो वशमायान्ति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम् भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। सर्वसिद्धिप्रदबगलाष्टोत्तरशतनाम स्तोत्रम्। ॐ।